देवी एकाग्रासीत् सैव जगत अण्डं सृजत् कामकालेति विज्ञायते शृङ्गारकलेति विज्ञायते तस्या एव ब्रह्माजी जनत् विष्णुर्जी जनत् रुद्रसजी जनत् सर्वे मारुतगण आजी जनत् भोग्यं जी जनत् सर्वं जी जनत् सर्वं शाक्तं जी जनत् अण्डजां स्मेदामुद्गीजा जरायुजां यत् किञ्चित् ततः प्राणिस्थावरे जङ्गमं मनुष्यं जी जनत् सैषा पराशक्ति सैषा साम्भवी विद्या काली विद्येति वा आदि विद्येति वा सादि विद्येति वा रहस्यमूमाङ्गवाची प्रतिष्ठा सैव पुरत्रयं शरीरत्रयं व्याप्तबाहिरन्तरं भाषयन्ति देशकाल वस्तु अन्तरसन्तान महात्रिपुरसुन्दरी वै प्रत्यकिञ्चित्